अमृतस्ताय विद्महे महाशक्ति नेत्राय धीमहि तन्नो अप्पाजि प्रचोदयात्। ॐ सुवर्णरुष्टिं कुरु मे गृहे श्रीः सुधान्यवृत्तिं कुरु मे गृहे श्रीः कल्याणवृत्तिं कुरु मे गृहे श्रीः विभूतिवृत्तिं कुरु मे गृहे श्रीः सुवर्णरुष्टिं कुरु मे गृहे श्रीः सुधान्यवृत्तिं कुरु मे गृहे श्रीः कल्याणवृत्तिं कुरु मे गृहे श्रीः विभूतिवृत्तिं कुरु मे गृहे श्रीः सुवर्णरुष्टिं कुरु मे गृहे श्रीः सुधान्यवृत्तिं कुरु मे गृहे श्रीः कल्याणवृत्तिं कुरु मे गृहे श्रीः विभूतिवृत्तिं कुरु मे गृहे श्रीः लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। सर्वं श्री जगदम्बार्पणमस्तु। सर्वं श्री गुरुजन